करोमि। ह्यः अस्माकं यद् व्याख्यानम् आसीत् अभिधानञ्च प्रायेण तिङ्कृत तद्धित समासैः इति वाक्यस्य विस्फोरणं मया शेखरोक्तदिशा कृतम्। अस्मिन् व्याख्याने अस्मिन् वाक्ये दीक्षितेन त्रीणि उदाहरणानि दत्तानि सन्ति। हरिः सेव्यते लक्ष्म्या सेवितः सत्यः एवञ्च प्राप्तानन्दः। तत्र हरिः सेव्यते लक्ष्म्या सेवितः इत्यादौ अनयोः आचार्योः किमपि वैषम्यं नासीत्, किन्तु सत्यः इत्यस्मिन् विषये दीक्षितोक्तं मतं नागेशः न सहते। प्राप्तानन्दः इति समासविषयकं यद् उदाहरणं दीक्षितेन दत्तम् उक्तस्य अभिधानस्य तत्रापि अतः पुनश्च प्राप्तानन्दः इति समासविषये नागेशभट्टेन बहुधा तावद् व्याख्यातं श्रीमद्भिः सर्वैः श्रुतं। भाष्यादिकं यत्किमपि आसीत् तत्सर्वम् उपन्यस्तम्। इदानीं नागेशभट्टः अनभीतीति सूत्रविषये अन्तिमं व्याख्यानं करोति। अद्यैव अनभीताधिकारविषयकः विचारः समाप्तो भविष्यति। कर्मसंज्ञाविधायकं द्वितीयं सूत्रं च आगमिष्यति तथा युक्तं चानीप्सितम्। अद्य अभिधानञ्च प्रायेण तिङ्कृतद्धित समासैः यद् दीक्षितेन उक्तं तत्र प्रायेण इत्यस्य किं प्रयोजनमासीत्, प्रायेण इत्यस्य फलं किम् आसीत्, दीक्षितस्य मनसि प्रायेण इत्यस्य प्रयोजनं फलं किम् आसीत्, एतद् विस्फोरयितुं खण्डयितुं दीक्षितं तावत् समन्वयितुं नागेशभट्टः इदानीं प्रयतते। तत्र प्रायेण इत्यस्य कः अर्थः भवति इति श्रीमन्तः सर्वे जानन्त्येव। प्रायेण इत्यस्य अर्थः क्वचित् इति। प्रायेण शब्दः क्वाचित्कं द्योतयति। यत्किमपि अस्माभिः प्रतिज्ञायते तादृशे प्रतिज्ञावाक्ये क्वाचित्कत्वं बोधयितुम् एव प्रायेण शब्दस्य सर्वत्र उपन्यासो विद्यते। यथा पुंसि संज्ञायां घः प्रायेण, अत्रापि प्रायेण। तर्हि प्रायेण पुंसि भवति, प्रायेण घः भवति, प्रायेण संज्ञायां कुत्र प्रायेण इत्यस्य अन्वयः तदा भवति इति प्रायेण इत्यस्य अन्वयः संज्ञायां क्वचित् असंज्ञायाम् एवमपि पक्षः आगतः आसीत् यस्य खण्डनं विद्यते। तर्हि प्रायेण संज्ञायां प्रायेण घः एतस्मिन् विषये प्रायेण इत्यस्य अर्थः क्वाचित्कम् इति, क्वचित् एवं भवति। तथैव प्रायेण अभिधानं तु प्रायेण तिङ्कृतद्धित समासैः इति प्रायेण शब्दस्य उपादानं दीक्षितेन मूलवाक्ये कृतं। तर्हि प्रायेण इति शब्दः क्वाचित्कं बोधयति। तथा च तिङ्कृतद्धित समासैः यत् अभिधानं भवति तत् क्वचित् भवति। क्वचित् तिङ्कृतद्धित समासैः अभिधानं न भवति, अन्येनापि केनचित् उपायेन कर्मणः अभिधानं भवति। तच्च किं तत्त्वं तत् सच उपायः कः, येन अन्येन केनचित् उपायेन कर्मणः अभिधानम्। अतएव प्रायेण इत्यस्य उपादानं कृतं, यस्य तात्पर्यं दीक्षितः स्वयमेव तावद् विस्फोरयति। प्रायेण इत्यस्य प्रयोजनमाह क्वचिन्निपातेनापि अभिधानं विषवृक्षोपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतम् इति सिद्धान्तकौमुद्याम् इदं वाक्यम् आगतं। श्रीमन्तः सर्वे जानन्त्येव। तर्हि क्वचिन्निपातेन यद् इदम् आयाति तर्हि प्रायेण इत्यस्य तावद् विवरणं वर्तते। यदि परिगणनवाक्ये दीक्षितोक्तपरिगणनवाक्ये प्रायेण इति पदं न स्यात् तदा क्वचिन्निपातेनापि अभिधानम् इदं वाक्यं नागच्छेत। अतः अभिधानं तु तिङ्कृतद्धित समासैः यत् प्रतिज्ञायते अस्माभिः तत् प्रायेण प्रतिज्ञायते। यथा प्रायेण पूर्वपदार्थ प्रधानो अव्ययीभावः, प्रायेण उत्तरपदार्थ प्रधानो तत्पुरुषः, क्वचित् उत्तरपदार्थ प्रधानो न भवति, क्वचित् पूर्वपदार्थ प्रधानो न भवति। अतः यथा प्रायेण इति उच्यते, प्रायेण शब्दः तत्र पूर्वपदार्थ प्रधानीभूते अव्ययीभावे समासे इत्यत्र क्वाचित्कत्वं बोधयति। तथैव अभिधानं तु तिङ्कृतद्धित समासे इत्याकारकं यत् परिगणित तर्हि सर्वाण्यपि तत्त्वानि क्वाचित्कानि सन्ति
एतत् नियतानि न सन्ति यत् तिङैव अभिधानं कृदैव अभिधानं कृदेव अभिधानं तिङेव अभिधानं समास शब्दैरेव अभिधानं एवं भूतः कश्चन नियतः कश्चन नियन्त्रितः नास्ति। क्वचित् अन्येनापि साधनेन कर्मणः अभिधानं भवति यस्य विस्फोरणं करोति दीक्षितः निपातेन अभिधानं क्वचित् निपातेनापि अभिधानं विषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतम् इदं वाक्यम्। अत्र विषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतम् इत्यत्र संवर्ध्य इति क्रिया वर्तते। तर्हि संवर्ध्य क्रिया अत्र अक्त्वा प्रत्ययः एवञ्च अक्त्वा प्रत्ययस्य स्थाने लेप् प्रत्ययः। तर्हि संवर्धनात्मिका या क्रिया वर्तते पूर्वकालिक या क्रिया वर्तते संवर्ध्य संवर्धनं विधाय इत्यर्थः। तर्हि संवर्धन रूपा या क्रिया वर्तते तस्याः क्रियायाः कर्म विषवृक्ष इत्याकारकं कर्म वर्तते। यदि संवर्धन क्रिया निरूपित कर्मत्वं विषवृक्षे तर्हि विषवृक्ष शब्दात् द्वितीया प्राप्ता न उत्तरे उत्तर वाक्ये आहोस्थित तस्मिन्नेव वाक्ये अग्रे एवं भूतं क्रियापदं नास्ति जेन क्रियापदेन एवंच क्रियाबोधक शब्दोत्तरेण केनचित् प्रत्ययेन विषवृक्ष वृत्ति कर्मत्वम् उक्तं स्यादिति। अतः अत्र संवर्धिति अक्त्वा प्रत्ययः कर्मणि नैव आगच्छति जेन विषवृक्ष वृत्ति कर्मत्वम् उक्तं स्यात्। अक्त्वा प्रत्ययस्तु भावे आगच्छति समानकर्तृकयोः पूर्वकाले अक्त्वा समानकर्तृकयोः क्रिययोः व्यापारवाचकयोः व्यापारयोः सतोः पूर्वकालिक व्यापारवाचको यो धातुः तस्मात् धातोः अक्त्वा प्रत्ययः भवति। समासे अनै पूर्वो अक्तो लेप इति सूत्रेण अक्त्वा प्रत्ययस्य स्थाने लेप भवति। तर्हि अत्र अक्त्वा प्रत्ययः समानकर्तृकयोः व्यापारयोर्मध्ये पूर्वकालिक व्यापारवाचकात् धातोः यः अक्त्वा प्रत्ययः तस्य स्थाने यः लेप प्रत्ययः स तु भावार्थकः न तावद् कर्मणि आगच्छति न वा कर्तरि आगच्छति। तस्मात् कर्मणः उक्तत्वं नास्ति अक्त्वा प्रत्ययेन लेप् प्रत्ययेन वा। अतः कर्मणः तावदनुक्तत्वम् अतः अनुक्ते कर्मणि विषवृक्षवृत्ति यत् कर्म तदनुक्तं कर्म तादृशे अनुक्ते कर्मणि कर्मणि द्वितीया इति सूत्रात् द्वितीया कथं न भवति इति प्रश्नः दीक्षितस्य मनसि वर्तते इति। तादृशं प्रश्नं मनसि कृत्य इदानीं कथयति। अत्र न तिङ् वर्तते येन कर्मणः उक्तत्वं स्यात् न वा समासः वर्तते येन कर्म उक्तं स्यात् न वा तद्धितः कश्चित् वर्तते येन कर्म उक्तं स्यात् न वा कृत प्रत्ययः कश्चित् वर्तते येन कृत प्रत्ययेन तावद् विषवृक्षवृत्ति कर्मत्वम् उक्तं स्यात्। तर्हि कः उपायः येन उपायेन विषवृक्षवृत्ति कर्मत्वम् उक्तं स्यात् येन अत्र प्रथमा आगच्छेत् इदं वाक्यं साधु संपन्नं स्यात्। तदा दीक्षितः कथयति अत्र एके उपायः निपातेन अत्र कर्मणः अभिधानं वर्तते। तत् स च निपातः कः येन निपातेन कर्मणः अभिधानं वर्तते। अत्र केचन विद्वांसः वदन्ति मम संप्रदाये एतादृशी स्थितिः नास्ति। केचन जे अन्ये सन्ति काश्याम् अनेकविधाः संप्रदायाः विद्वांसः शाब्दिकाः वैयाकरणाः भवन्ति स्म। तत्र केचन वदन्ति स्म यत् विषवृक्षोपिति अपि शब्देन अपि इत्याकारक निपातेन विषवृक्ष वृत्ति कर्मत्वम् उक्तं वर्तते। तस्मादेव अनुक्त कर्मणः अभावादेव अत्र द्वितीया न भवति इति केचन वदन्ति स्म काश्याम्। किन्तु मम गुरुचरणाः ये भवन्ति स्म अस्माकं सर्वथा ईश्वरस्वरूपाः परमोदाराः आचार्याः पंडितप्रवराः श्री राम मनोहर मिश्र महाभागा येषां सानिध्येन समग्रं व्याकरणं शास्त्रं न केवलम् अधीतम् अभ्यसितं च। तैः किमुक्तम् अत्र विषये तैरुक्तं ये केचन काशीस्थाः बाह्याः वा ये केचन एवं भूताः विद्वांसः सन्ति ये कथयन्ति अपीत्याकारक निपातेन विषवृक्ष वृत्ति कर्मत्वम् उक्तं तन्मतं मह्यं न रोचते इति अस्मद् गुरुचरणानां मिश्र महाभागानां इदं तात्पर्यम् आसीत्। तान् वारं वारं संस्मृत्य
संस्मरणं विधाय तेषां चरणयोः प्रणतिञ्च विधाय येषां साहाय्येन येषां कृपया च कृपादृष्टिं सम्प्राप्य काश्याम् इदानीं सिंहवत् अस्माभिः अत्रापि कार्यं क्रियते तेषामेव सर्वविधं साहाय्यम् आशीर्वचांसि वर्तन्ते। तैरुक्तं श्रीमन्तः शृण्वन्तु, तैरुक्तम् अत्र अपि शब्देन अपिति निपातेन विषवृक्ष वृत्तिकर्मत्वम् उक्तमेव नास्ति। तत्र निपात शब्देन किं ग्राह्यं तदा तेषाम् अभिप्रायः आसीत् यद् असाम्प्रतम् इत्येतद् घटक यत् साम्प्रतम् इत्याकारकं निपात वर्तते तेन निपातेन तर्हि असाम्प्रतम् इत्येतद् घटक युज्यते समानार्थक असाम्प्रतम् इति इत्येतद् घटक साम्प्रतम् इति निपातेन। अतएव दीक्षितस्तावत् कथयति न युज्यते इत्यर्थः। असाम्प्रतम् इत्यस्य विवरणं करोति दीक्षितः सिद्धान्तकौमुद्यां न युज्यते इत्यर्थः। युज्यते इति दीक्षितैः तावत् प्रयुज्यते। युज्यते इत्यत्र कर्मणि प्रत्ययः। युज्यते इति कस्य विवरणम्? असाम्प्रतम् इत्येतद् घटक साम्प्रतम् इति निपातस्य। तर्हि विवरण विव्रीयमाणयोः समानार्थकत्वम्। यदि युज्यते इति विवरणं साम्प्रतम् इत्यस्य निपातस्य, न युज्यते इत्यस्य विवरणम् असाम्प्रतम् इत्यस्य निपातस्य, तर्हि युज्यते इति शब्देन विवरणेन युज्यते इति विवरणेन तावद् कर्मणः बोधो भवति। युज्यते इति विवरणेन कर्मणः बोधो भवति। तर्हि विव्रियमाणेन असाम्प्रतम् इत्येतद् घटक साम्प्रतम् इति निपातेन कर्मणः बोधो भविष्यत्येव। कथं? विवरण विव्रीयमाणयोः समानार्थकत्वात्। अतः युज्यते समानार्थ गुरुचरणानाम् अयम् अभिप्रायः यत् युज्यते समानार्थक असाम्प्रतम् इत्येतद् घटक साम्प्रतम् इति निपातेन विषवृक्ष वृत्ति कर्मत्वम् अभीतम् अतएव कर्मणि द्वितीया इति सूत्रेण तत्र विषवृक्ष पदात् द्वितीया नागच्छति इति गुरुचरणानाम् अयम् अभिप्रायः मया भवतां सर्वेतां विदुषां पुरतः तावत् प्रस्तुतः। तर्हि भवद्भिः सर्वैः सम्यक्तया अवगतं यत् यदि अपीति निपातेन विषवृक्षवृत्तिकर्मत्वम् उक्तं स्यात् तदा कथं दीक्षितः सिद्धान्तकौमुद्याम् एवं ब्रूयात् न युज्यते इत्यर्थः। एतस्य विवरणस्य आवश्यकता का आसीत्? कः विवरणकथनस्य आवश्यकता एव नासीत्। किन्तु सिद्धान्तकौमुद्यां महान् वैयाकरणः शाब्दिकः दीक्षितः यत् विवरणं तावत् करोति असाम्प्रतम् इत्यस्य न युज्यते तस्य अयमेव अभिप्रायः इदमेव तात्पर्यं यद् विवरणेन तावत् कर्मणः तावत् प्रतीतिः भवति तर्हि विव्रियमाणेन असाम्प्रतम् इति घटक साम्प्रतम् इति निपातेन विव्रियमाणेन निपातेन कर्मणः प्रतीतिः भविष्यति। अतएव तत्र विषवृक्षवृत्तिकर्मत्वम् उक्तं तस्मात् द्वितीया न आगता इति दीक्षितस्य अभिप्रायः गुरुचरणैः सम्यक्तया अध्यापन काले तावद् विस्फोरितः दीक्षिताभिप्रायः। अतः गुरुप्रसादेन तेषाम् अभिप्रायः मया भवतां पुरतः उपस्थापितः। सिद्धान्तकौमुद्यां यत् तात्पर्यम् आगतम् आसीत्। इदानीं सिद्धान्तकौमुदीस्थं वाक्यं गृहीत्वा नागेशभट्टः किं कथयितुमिच्छति अत्र विषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतम् इत्येतस्मिन् विषये तत्र नागेशभट्टः किं तावत् कथयितुमिच्छति, किं दीक्षितं स्वीकरोति अस्मिन् विषये यत् युज्यते समानार्थक असाम्प्रतं घटक साम्प्रतमिति निपातेन विषवृक्ष वृत्तिकर्मत्वम् अभीतम् अतएव निपातेन अभिधानात् द्वितीया नागता यत् तावत् क्वचित् प्रायेण इत्यस्य यत् प्रयोजनं दत्तवान् दीक्षितेन तत् तात्पर्यं नागेशः सहते आहोषित न सहते एतत् सर्वम् अहम् अद्य विस्फोरयितुं नागेशस्य तात्पर्यम् इदानीम् उपस्थापयितुम् अहं प्रयते। नागेशभट्टः कथयति दीक्षितेन यत् सिद्धान्तकौमुद्याम् उक्तं तद् मह्यं न रोचते, न तावत् अहं सहे। किं न सहे? तत्र नागेशः कथयति अहं न सहे। कथं? यत् परिगणनम् उक्तं दीक्षितेन अभिधानं च प्रायेण तिङ्कृतद्धित समासैः इत्यपि न तावत् मह्यं रोचते। परिगणनस्य आवश्यकता एव नास्ति। यतोहि अनभिहिताधिकारः व्यर्थः। शब्दशक्तिस्वभावात् क्वचित्
कटादि पदम उद्भूत शक्तिमत्वेन कर्मणः उपस्थापकम सत्यादि शब्दः न उद्भूत शक्तिमत्वेन कर्मणः उपस्थापकम अतः द्वितीया स्वयमेव न प्राप्तम अनिभीताधिकारः व्यर्थः अतः परिगणनमपि व्यर्थम परिगणनस्य यत् प्रयोजनं दत्तमासीत् दीक्षितेन कटं भीष्मं कुरु तस्यापि तावद् व्याख्यानं भाष्यकारेण कृतं तस्मात् परिगणनं निष्प्रयोजनम् इति खण्डितम्। यदि परिगणन वाक्ये घटकीभूतं यत् प्रायेण तस्यापि इदानीं खण्डनं करणीयं यतो हि प्रायेण इत्यस्य प्रयोजनं दीक्षितस्तावद् यद्दत्तवान् विषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतम् अत्र युज्यते समानार्थक असाम्प्रतम् इत्येतद् घटक साम्प्रतम् इति निपातेन विषवृक्षवृत्ति कर्मत्वं यद् अधीतं यदत्र दीक्षितेन उक्तं तत्र नागेशः कथयति इदं मतम् इदं तात्पर्यं दीक्षितस्य मह्यं न रोचते तस्मात् शेखरे तावत् नागेशभट्टः ब्रवीति परे तु इति शब्देन। अत्र शेखरकारः सर्वप्रथमम् अत्र विषये किं कथयति प्राचीनानुसारेण शेखरस्य वाक्यम् अहं ब्रवीमि भवन्तः सुसावधानेन शृण्वन्तु। शेखरकारः कथयति प्राचीनानुसारेण प्रायेण इत्यस्य फलम् आह विषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतम् प्राचीन मतानुसारेण तस्मात् किं ज्ञातं भवति नव्यैः इदं मतं नाङ्गीक्रियते नाभ्युपेयते यतो हि स्वयमेव नागेशः कथयति प्राचीन मतानुसारेण प्राचीनैः दीक्षित प्रभृतिभिः आचार्यैः यत् उक्तं प्रायेण इत्यस्य प्रयोजनं विषवृक्षोऽपि तत् प्राचीन मतानुसारेण इदं फलं न मन मतानुसारेण नव्यैः न तावद् अभ्युपेयते तस्मात् किम् अभ्युपेयते इत्तावन् नागेशः कथयति परे तु अत्र इदं मतं प्राचीन मतानुसारेण मन मतं किमस्ति स्वकीयं मतं परे इति शब्देन स्वीयं मतम् इदानीम् उपस्थापयन्नाह नागेशभट्टः। सः कथयति परे तु अत्र इत्यस्य अर्थः विषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतम् इत्येतद् वाक्यघटक विषवृक्ष इत्याकारकं यत् प्रातिपदिकं तेन प्रातिपदिकेन प्रतिपादितं यत् कर्मत्वं तस्य कर्मणः विषये मदीयं मतम् इदं वर्तते। सर्वप्रथमं नागेशः किं विचारयितुमिच्छति भवन्तः अपि शृण्वन्तु विभावयन्तु। नागेशस्तावत् विचारयति विषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतम् अत्र क्रियाद्वयी वर्तते भवन्तः विभावयन्तु। क्रियाद्वयी वर्तते एका क्रिया संवर्धन क्रिया द्वितीया क्रिया छेदन क्रिया। छेत्तुम् इत्यत्र छेदन क्रिया तुमुन् प्रत्ययः आगतः भविष्यदर्थे भविष्यत्यर्थे तु भविष्यत्काले भविष्यत्कालिक व्यापारे तुमुन् प्रत्ययः सर्वदैव आगच्छति। क्रियार्थोपदस्य तुमुन् प्रत्यय विधायकं सूत्रं किमस्ति तुमुन् अणुगुलौ क्रियार्थायां क्रियायां तुमुन् अणुगुलौ क्रियार्थायां क्रियायां इत्येतत् सूत्रेण तुमुन् प्रत्ययो भवति भविष्यत्कालिक व्यापारे भवति क्रियार्थायाः क्रियायाः सत्त्वे यदि क्रियार्था क्रिया उपपदा भवति क्रियार्था क्रिया समीपे उच्चरिता भवति तत्र भविष्यत्कालिके व्यापारे तुमुन् अणुगुल प्रत्ययौ आगतौ भवतः। तर्हि इदानीं क्रियाद्वयी वर्तते अस्मिन् वाक्ये संवर्धन क्रिया एवंच छेदन क्रिया। छेदन क्रिया तुमुन् प्रत्यांतेन उपस्थापिता भवति संवर्धन क्रिया लेव प्रत्यांतेन कृदन्तेन उपस्थापिता भवति। तर्हि संवर्धन क्रिया निरूपिता कर्मता विषवृक्षे अस्ति विषवृक्षं संवर्ध्य किन्तु छेत्तुम् इत्यत्र छिद धातोः यह तुमुन् प्रत्ययः वर्तते सः तुमुन् प्रत्ययः केन सूत्रेण आगमिष्यति कथम आगमिष्यति इति आदौ विचार्यं यतो हि तुमुन् प्रत्ययः क्रियार्थायां क्रियायां तुमुन् अणुगुलौ क्रियार्थायां क्रियायां आगच्छति। तुमुन् प्रत्ययः क्रियार्था क्रिया अत्र नास्ति विषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतम् इत्यत्र क्रियार्था क्रिया अस्त्येव नहीं। अतः क्रियार्था क्रियोपपदत्वाभावात् छिद धातोः अत्र तुमुन् प्रत्ययः न प्राप्तः। यदि तुमुन् प्रत्ययः न प्राप्तः तथा छेत्तुम् इत्येतद् तुमुन् प्रत्यांत घटितं वाक्यम् असाधु। अतः तुमुनः साधुत्वाय किमपि कल्पनीयं येन तुमुन् प्रत्ययस्य साधुत्वं भवेत्। यदि उच्येत यदि एवं उच्यते एकं सूत्रं सक धृस् ज्ञाप इत्यादि लंबायमानं कृदंत प्रकरणे सूत्रं
कृदंत प्रकरणे तुमुन विधायकानि बहूनि सूत्राणि सन्ति। बहूनि इत्यस्य अर्थः त्रीणि चत्वारि वा सूत्राणि। तर्हि तुमुन अणुबुलौ क्रियार्थायां उपपदे भविष्यदर्थे भविष्यत्कालिक व्यापारे एतौ प्रत्ययौ तावत् धातोः भवतः कृष्णं द्रष्टुम याति कृष्णं दर्शको याति। द्वितीयं सक दृश्य ज्ञापि इत्याकारकं सूत्रम सक धृसादि समभिभ्याहारे तेन सूत्रेण तुमुन प्रत्ययः भवति। सक धृसादि उपपदत्वम् अत्र नास्ति। अतएव सकादीनाम उपपदत्वाभावात् छिद धातोः तुमुन प्रत्ययः न प्राप्तः। न वा तुमुन अणुबुलौ क्रियार्थायां सूत्रेण प्राप्तः क्रियार्था क्रियोपपदत्वाभावात्। न वा सक धृसादि योगाभावात् सक धृसादि धृस ज्ञाप इत्यादि सूत्रेण तुमुन प्रत्ययः प्राप्तः। तर्हि तुमुनः साधुत्वं कथं करणीयम् इति आदौ नागेश भट्टः विचारयितुम् इच्छति अस्मिन् वाक्ये। यदि पुनः कथं भवेत् तुमुन प्रत्ययः तदा नागेशः कथयति एकं सूत्रं वर्तते समान कर्तृकेषु तुमुन इति सूत्रम्। समान भोक्तुम इच्छति इति तस्य उदाहरणं। देवदत्तः भोक्तुम इच्छति भोक्तुम वष्टि भोक्तुम वाञ्छति एतादृशम् उदाहरणं सिद्धान्तकौमुद्यां दत्तं वर्तते। समान कर्तृकेषु तुमुन। तर्हि समान कर्तृकेषु व्यापारेषु सत्सु तर्हि समान कर्तृकेषु अत्र इदं सूत्रम् अक्रियार्थोपपदकं सूत्रमिति। यत्र क्रियार्था क्रिया उपपदा भवति तत्र तु तुमुन अणुबुलौ क्रियार्थायाम् इदं सूत्रं प्रवर्तते। यत्र क्रियार्था क्रिया न भवति तदर्थम् अस्य सूत्रस्य आरम्भः सिद्धान्तकौमुद्यां मूले आगतम्। समान कर्तृकेषु तुमुन इत्यस्मिन् सूत्रे मूले एव आगतम् अस्य सूत्रस्य आरम्भस्य। किमर्थम् इदं सूत्रम् आरभ्यते तदा उक्तम् अक्रियार्था क्रिया यत्र न भवति तदर्थम् एतस्य सूत्रस्य आरम्भः इति सिद्धान्तकौमुदीकारेण उक्तं तत्र मूले कृदन्त प्रकरणे। तस्मात् समान कर्तृकेषु तुमुन इत्यत्र इच्छादि अध्याहारी इस धात्वर्थ योगे यत्र इच्छादि बोधक धातूना समभिभ्याहारः तत्र इच्छार्थक यह धातुः तस्मात् धातोः कश्चित् प्रत्ययः तत्प्रत्यांत समभिभ्याहारे समान कर्तृकेषु सत्सु तत्र तुमुन प्रत्ययः आगच्छति समान कर्तृकेषु तुमुन इति एतस्मात् सूत्रात्। तर्हि इच्छार्थक धातूनां समभिभ्याहारे क्रियार्था क्रियायाः उपपदत्वाभावे च समान कर्तृकेषु सत्सु धातोः तुमुन प्रत्ययः भवति इति समान कर्तृकेषु तुमुन सूत्रस्य अर्थः। तर्हि अत्र छेत्तुमित्यर्थ क्रियार्था क्रिया नास्ति। अतः समान कर्ता वर्तते। विषवृक्षोपि संवर्ध इत्यत्र कयोः धात्वर्थयोः कर्ता समानः तत्र इष्यते इत्यस्य अध्याहारः कर्तव्यः। इच्छार्थक पदम इच्छार्थबोधकं पदम अध्याहृत्य तदर्थबोधक पद समभिभ्याहारे अत्र तुमुन प्रत्ययः कर्तव्यः समान कर्तृकेषु तुमुन सूत्रेण यथा भोक्तुम इच्छति इत्यत्र न तावद् क्रियार्था क्रिया वर्तते किन्तु इच्छति इत्यस्य समभिव्याहारः वर्तते। तथैव अत्रापि इच्छार्थक धातूनां समभिव्याहारे अत्र तुमुन प्रत्ययस्य साधुत्वं करणीयं। तर्हि इच्छार्थक धातुः अत्र न विद्यते तस्मात् इष्यते इत्यस्य अध्याहारः क्रियते। यदि इष्यते इत्यस्य पदस्य अध्याहारः क्रियते तर्हि छेत्तुम् इष्यते इति पदद्वयं भवति। तर्हि छेत्तुम् इष्यते इत्यत्र छेत्तुम् इत्यस्य कर्ता इष्यते इत्यस्य कर्ता समानेव। अतः समान कर्तृकेषु सत्सु इष्यते इत्यस्य अध्याहारे सति इष्यते इत्यस्य योगे छिद धातुः अत्र तुमुन प्रत्ययः आगतः। छेदन विषयिणी या इच्छा छेत्तुम् इष्यते इत्यस्य अर्थः छेदन विषयिणी या इच्छा तस्याः इत्यस्य अर्थः अन्याय्यत्वं। छेदन विषयिणी इच्छा अन्याय्या इत्यर्थः। तर्हि छेदन विषयिणी इच्छा अन्याय्या। तर्हि अत्र इष्यते इत्यत्र यह प्रत्ययः आगतः सः ते इति प्रत्ययः कर्मणि प्रत्ययः आगतः। यदि कर्मणि प्रत्ययः आगतः तर्हि तिङ् प्रत्ययेन विषवृक्षवृत्तिकर्मत्वं स्वयमेव उक्तम्। यदि स्वयमेव उक्तं तदर्थं तावत् न प्रायेण इति पदं देयं न वा निपातेन अभिधानं भवति इति वक्तव्यं।
तस्मात् निपातेन अभिधानान विधान व्यवस्था न स्वीकर्तव्या यतो हि अत्र तिङा हरि सेव्यते इत्यत्र यथा विधानं तिङ प्रत्ययेन भवति तथैव विश्ववृक्षोऽपि संवर्धो स्वयं छेत्तुम् इष्यते इत्यत्र इत्येतद् घटक तिङ इत्याकारक यः ते प्रत्ययः ते प्रत्ययेन तावत् विश्ववृक्षवृत्तिकर्मत्वम् इदानीम् उक्तं वर्तते। यथा ग्रामः गन्तुम् इष्यते इत्यादाविव भवद्भिः श्रुतमेव ग्रामो गन्तुम् इष्यते। अत्र ग्रामो गन्तुम् इष्यते इत्यत्र इष्यते समभिव्यहारात् गन्तुम् इत्यत्र तुमुन् प्रत्ययः। तर्हि गमनक्रिया निरूपित कर्मत्वं वर्तते तावत् ग्रामी, किन्तु इष्यते इत्यत्र ते प्रत्ययेन ग्रामवृत्तिकर्मत्वम् अभिहितम्। अतएव यथा तत्र द्वितीया न भवति तथैव विश्ववृक्षोऽपि छेत्तुम् इष्यते इत्यत्र संवर्ध्य वर्धनं संवर्धनं विधाय तत्र विश्ववृक्षः छेत्तुम् इष्यते तदा अन्याय्यम्। अतः इष्यते इत्यत्र ते प्रत्ययेन विश्ववृक्षवृत्तिकर्मत्वम् इदानीम् उक्तं वर्तते। अतः यथा ग्राम शब्दात् द्वितीया नागता ग्रामो गन्तुमिष्यते इत्यत्र तथैव अत्रापि विश्ववृक्षोऽपि छेत्तुमिष्यते इत्यत्रापि द्वितीया नागता भविष्यति। तदर्थं निपातेन विधानं भवति इदं न स्वीकार्यम् इति नागेशभट्टः इदानीं प्रतिपादयितुमिच्छति। शेखरे यत्किमपि आगतम् अहं क्रमेण पठामि, भवन्तः शृण्वन्तु। कदाचित् पङ्क्तौ किमपि काठिन्यम् आगमिष्यति चेत् यतो हि बहुवीनां पंक्तीनां तात्पर्यं मया भवतां पुरतः उपस्थापितं। यदि पंक्तौ किमपि काठिन्यं विभक्ति योजने विस्फोरणे किमपि काठिन्यम् आगमिष्यति पुनः अहं तासां पंक्तीनां व्याख्यानं भवतां पुरतः करिष्यामि। इदानीं तावत् वाक्यानि शेखरस्थवाक्यानि अस्माभिः पठ्यन्ते। शेखरकारः कथयति विश्ववृक्षोऽपि संवर्धो स्वयं छेत्तुम् असाम्प्रतम् इत्यत्र परेतु अत्र मया पूर्वमुक्तं परेतु इत्यस्य अर्थः नागेशभट्टः स्वीयं मतम् इदानीम् उपस्थापयितुम् इच्छति। अत्र इत्यस्य अर्थः विश्ववृक्षोऽपि संवर्ध इत्यस्मिन् वाक्ये एतद् वाक्यघटकीभूतः छेत्तुम् इत्याकारकं यत् कृदन्तं पदं तस्मिन् कृदन्ते पदे तुमुनः साधुत्वाय नागेशभट्टः किं कथयति? तुमुनः साधुत्वाय तुमुन् प्रत्ययस्य साधुत्वं करणाय। तुमुन् प्रत्ययस्य साधुता कथं स्यात्? यतो हि क्रियार्था क्रिया न वर्तते जेन तुमुन् प्रत्ययः आगच्छेत्, सकधृसादि योगः न वर्तते जेन तुमुन् प्रत्ययः आगच्छेत्। तस्मात् तुमुन् प्रत्ययः छिद्धातुः कथम् आगमिष्यति इति विचारप्रसंगे नागेशः कथयति तुमुन् प्रत्ययस्य साधुत्वाय इष्यते इति अध्याहारः आवश्यकः। इच्छार्थक क्रियायाः अध्याहारः कर्तव्यः। यतो हि इच्छार्थेषु उपपदेषु समानकर्तृकेषु सत्सु तुमुन् प्रत्ययः भवति इति समानकर्तृकेषु तुमुन् इत्याकारकं यत् सूत्रं तत्सूत्रं क्रियार्थायां क्रियायां न प्रवर्तते, इच्छार्थेषु योगे प्रवर्तते। अतः तस्य सूत्रस्य प्रवृत्तिः यथा स्यात् तदर्थम् इष्यते इति अध्याहारः आवश्यकः। यदि इष्यते इत्यस्य अध्याहारः क्रियते तदा विश्ववृक्षः संवर्ध विश्ववृक्षः छेत्तुम् इष्यते यत् तद् असाम्प्रतम् अन्याय्यम् इति वाक्यार्थः। यदि अग्रे कथयति नागे अन्यथा इत्यस्य अर्थः इष्यते इत्यस्य अध्याहारा भावे। यदि इष्यते इत्याकारकं पदम् इच्छार्थक पदस्य अध्याहारः न क्रियते अनध्याहारे क्रियार्था क्रियोपदत्वाभावात् क्रियार्था क्रिया न वर्तते जेन तुमुन् अणुबुलौ क्रियार्थायां क्रियायाम् इति सूत्रेण तुमुन् प्रत्ययः आगच्छेत् एतस्य सूत्रस्य प्रवृत्तिर्वा स्यात् जेन छेत्तुम् इत्यत्र तुमुनः साधुत्वं स्यात्। अतः क्रियार्था क्रियो उपपदत्वाभावात् सक धृस इत्यत्र सकादि योगाभावात्। यतो हि सक धृस ज्ञाप्य इति सूत्रं लम्बायमानं यत् सूत्रं तत्सूत्रं सकादि योगे एव तुमुन् प्रत्ययं करोति। अत्र सकादि योगाभावात् सह तुमुन् प्रत्ययः छेत्तुम् इत्यत्र दुर्लभः स्यात् अन्यथा दुर्लभः स्यात् यदि इष्यते इत्यस्य अध्याहारः न क्रियते। अध्याहारे तु यदि अध्याहारः क्रियते विश्ववृक्षोऽपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतम् इत्यस्मिन् वाक्ये छेत्तुम् इष्यते यत् तद् असाम्प्रतम् इत्यत्र इष्यते इत्यस्य अध्याहारे तु यदि अध्याहारः क्रियते तदा इच्छार्थेषु तुमुन् प्रत्ययः सुलभः। केन सूत्रेण सुलभः? समानकर्तृकेषु तुमुन् इत्याकारकं सूत्रम् इच्छार्थकेषु उपपदेषु समानकर्तृकेषु सत्सु तुमुन् प्रत्ययः स्यात् भोक्तुम् इच्छति भोक्तुम् वष्टि भोक्तुम् वाञ्छति
एतानि तस्य सूत्रस्य उदाहरणानि अतः तेन सूत्रेण छेत्तुम् इष्यते इत्यत्र तुमुन् प्रत्ययस्य साधुत्वाय इष्यते इत्यस्य अध्याहारः आवश्यकः अतएव तुमुन् प्रत्ययः अत्र सुलभः। यदि इष्यते इत्यस्य अध्याहारः तुमुनः साधुत्वाय क्रियते तदा इष्यते इति कर्मबोधकेन तिङ् प्रत्ययेन तिङन्तेन वा विषवृक्षवृत्ति कर्मत्वं स्वयमेव आञ्जस्येन इदानीम् अभिहितम्। यदि अभिहितं तदा स्वयमेव अत्र न प्राप्ता द्वितीया। अत्र प्रायेण इत्यस्य यत् प्रयोजनं दत्तवान् दीक्षितस्तावद् निपातेन क्वचित् अभिधानम् एतत् सर्वं व्यर्थं। नागेशः कथयति न दीक्षितमतं मह्यं रोचते इति। अतः विषवृक्षोऽपि संवर्ध्य छेत्तुम् इष्यते। इदानीं वाक्यस्य अन्वयं करोति नागेश भट्टः विषवृक्षोऽपि संवर्ध्य छेत्तुम् इष्यते इति असाम्प्रतं यद तद असाम्प्रतम अन्याय्यम इत्यर्थः। साम्प्रतम इत्यस्य अर्थः अन्याय्यम, असाम्प्रतम इत्यस्य अर्थः अन्याय्यम। अतः संवर्ध विषवृक्षोऽपि छेत्तुम् इदानीम् इष्यते यद तद असाम्प्रतम अन्याय्यम। अत्र अध्याहृत नागेशः किं कथयति अध्याहारः इष्यते इत्यस्य अस्माभिः कृतः। अतः अध्याहृतात् इष्यते इति पदघटकीभूतात् तिङ् शब्दात् अभिधानात् कर्मणः विषवृक्षवृत्ति कर्मणः अभिधानात् न द्वितीया अत्र द्वितीया न प्राप्ता इति नागेश भट्टेन इदानीं प्रायेण इत्यस्य यत् प्रयोजनं प्राचीनैः उक्तं तत् प्रयोजनम् इदानीं सर्वथा तैः प्रत्याख्यातं खण्डितं यत् इदं प्रयोजनं समीचीनं नास्ति। किञ्च अग्रे किं कथयितुम् इच्छति नागेशः? सः कथयति तादृशेच्छा छेदन विषयिणी इच्छायाः विषवृक्ष कर्मक छेदन विषयिणी या इच्छा ज्ञातं। तादृशेच्छायाः नागेशः कथयति तादृशी या इच्छा। तादृशी इच्छा इत्यस्य किं तात्पर्यं? छेदन इत्यत्र तादृशेच्छायाः छेदन विषयिणी इच्छायाः अन्याय्यत्वात्। छेदन विषयिणी इच्छा अन्याय्या इति। यदि इच्छायाः अन्याय्यत्वं तदा तद विषयस्य अन्याय्यत्वं सुतरां सिद्धं। यदि मदीया इच्छा अनुचिता तदा यद विषयिणी इच्छा तस्य विषयस्यापि अन्याय्यत्वं। मया उच्यते अहं स्वीकरोमि अहम् इच्छामि यत् गुण विषयिणी इच्छा अन्याय्या अनुचिता। तर्हि इच्छा यदि अनुचिता तदा इच्छायाः अनुचितत्वे तस्याः इच्छायाः यः विषयः गुण इति यः विषयः तस्यापि अन्याय्यत्वं। यदि अत्र छेदन विषयिणी इच्छा इत्यत्र इच्छायाः अन्याय्यत्वं तदा तद् इच्छायाः यः विषयः इदानीं छेदनभूतः यः विषयः तस्य विषयस्यापि अन्याय्यत्वं। तर्हि छेदनमपि अन्याय्यम्, इच्छायाः अन्याय्यत्वे तद् विषयस्यापि अन्याय्यत्वम् आगतं। तर्हि छेदनम् अन्याय्यम् इति आगतम्। मन्येहं सर्वैः ज्ञातं यदि कस्यचिद् विषयस्य यदि कस्याश्चिद् इच्छायाः अन्याय्यत्वं भवति तदा तस्याः इच्छायाः यः विषयः सोऽपि अन्याय्यो भवति। अत्र छेदन विषयिणी इच्छा इत्यत्र वर्तते तस्याः इच्छायाः अन्याय्यत्वम्। अतः तस्याः इच्छायाः यः विषयः छेदनभूतः विषयः तस्य विषयस्य छेदनस्यापि अन्याय्यत्वम्। अतः विषवृक्षस्य यत् छेदनं तदपि अन्याय्यं, छेदन विषयिणी या इच्छा तदपि अन्याय्या इति एतस्य वाक्यस्य तात्पर्यं नागेशभट्टेन अङ्गीकृतम्। अतः प्रायेण इत्यस्य किमपि तावत् प्रयोजनं नास्ति। न वा अभिधानं च तिङ्कृतद्धित समासै इत्यस्य किमपि प्रयोजनं। कथं भीष्मं कुरु यदासीत् तत् खण्डितं। न वा अनभिहिताधिकारे इत्यस्य प्रयोजनं। मया पूर्वमुक्तं हरिः सेव्यते इत्यत्र अनभिहिताधिकाराभावे कथं द्वितीया न भवति। मया उक्तमेव यत् हरिशब्देन शब्द शक्ति स्वाभाव्यात् उद्भूत शक्तिमत्वेन कर्मणः प्रतीतिर्न भवति। शब्द शक्ति स्वाभाव्यात् कटं करोति इत्यत्र कट शब्देन उद्भूत शक्तिमत्वेन कर्मणः प्रतीतिः। तर्हि कटम इत्यत्र उद्भूत शक्तिमत्वेन कर्मणः प्रतीतिः, कटः क्रियते इत्यत्र कट इत्यत्र उद्भूत कर्मत्वेन शक्तिमत्वेन कर्मणः प्रतीतिः न भवति। यथा कर्म शब्देन कर्म गच्छति इत्यत्र कर्म शब्देन न उद्भूत शक्तिमत्वेन कर्मणः प्रतीतिः, संप्रदान शब्देन न तादृश संप्रदानत्वस्य प्रतीतिः उद्भूत संप्रदानत्वेन, अतएव संप्रदानाय ददाति इति वाक्यं न भवति, कर्म गच्छति इति वाक्यं न भवति। अतः
शब्द शक्ति स्वाभाव्यात् जत्र उद्भूत शक्तिमत्वेन तस्य तस्य कारकस्य प्रतीतिः तत्रैव विभक्तिः आगच्छति यत्र उद्भूत शक्तिमत्वेन कारकस्य प्रतीतिः नास्ति तत्र आञ्जस्येन प्रथमा आगमिष्यति तदर्थम् अनभिहिताधिकारः इति अधिकार विधायकं सूत्रं नारब्धव्यं केवलं तस्यैव तात्पर्यग्राहकम् अनुवादकम् इति सर्वथा तावत् खण्डितं वर्तते इति। अग्रे नागेशः एकम् अपूर्वम् उदाहरणं दातुमिच्छति यत् उदाहरणं भवतां पुरतः अहम् उपस्थापयामि। तत्र एकं पद्यं तावत् माघेन शिशुपालवधे मन्येऽहम् उक्तं यत् चयस्त्विषामित्यवधारितं पुरा ततः शरीरीति विभाविता कृतिम् अग्रे क्रमादमुं नारदित्यबोधिशः इति एतादृशं पद्यं कविना तावत् उक्तं वर्तते। चयस्त्विषाम् इत्यवधारितं पुरा अस्य पद्यस्य एव अभिप्रायः स्वर्गतः नारद भगवान् नारदः स्वर्गतः द्वारिकायां तस्मिन् काले गच्छति स्म। नारदं दृष्ट्वा द्वारिकावासिनः जनाः किं तावद् अनुमानं कुर्वन्ति किं तावद् अवगच्छन्ति कः आगच्छति इति एतादृशी तावद् जिज्ञासा आसीत् द्वारिकावासिनां। तस्मिन् काले भगवान् श्रीकृष्णः अपि तावद् तिष्ठन् तत्र आसीत् द्वारिकायां। तत्र कः आगच्छति इति जिज्ञासा आसीत्। परस्परं तावत् द्वारिका यां निवासं कुर्वद्भिः जनैः तावत् परस्परं वार्तालापः तैः कृतः कः आगच्छति तया तस्मात् तैः विचारितं त्विषां चयः इति आगच्छति इति आदौ तैः ज्ञातं। त्विषां त्विट् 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 त्विषौ त्विषः त्विषं त्विषौ त्विषः विद्युच्चयः त्विट् इत्यस्य अर्थः विद्युत् इति। चयस्त्विषां त्विषां चयः विद्युच्चयः इति पुरा आदौ अवधारितं द्वारिकावासिभिः जनैः। तर्हि द्वारिकायां निवासं कुर्वद्भिः जनैः एवं आदौ अवधारितम् अत्र कश्चित् स्वर्गलोकात् त्विषां चयः आगच्छति इति आदौ तैः अवधारितम् अधिगतं च। चयस्त्विषामित्यवधारिता पुरा ततः शरीरी तदनन्तरं तैः तावद् ज्ञातं कश्चित् शरीरी वर्तते यः त्विषां चयः वर्तते सः शरीरी। तत्र आकृतिरपि दृश्यते आकृतिः विभाविता तैः। यः त्विषां चयः वर्तते तस्य चयस्य कश्चन शरीरः वर्तते तस्मात् अयं शरीरी इति। तर्हि एवं क्रमेण शनैः द्वारिकायां निवासं कुर्वद्भिः जनैः एवं अवधारितं शनैः क्रमेण यथाक्रमम् अयं नारदः इति अबोधि। अयं नारदः इति अबोधि। अत्र अबोधि इत्यत्र बुध धातुः वर्तते। बुध धातुः वर्तते तत्र दीपजन बुध पूरताइभ्यो अन्यतरस्याम् इति सूत्रेण चिण प्रत्ययो जातः। चिणो लुक् सूत्रेण तिप् प्रत्यय घटकस्य ता इत्यस्य लुक् भवति। अतः अयं चिण प्रत्ययः कर्तरि आगतः न कर्मणि आगतः। दीपजन बुध पूरताइभ्यो अन्यतरस्याम् इति सूत्रेण यः बुध धातोः चिण प्रत्ययः आगतः सः चिण प्रत्ययः कर्तरि आगतः। तस्मात् तेन चिण समभिभ्याहर्त ति प्रत्ययेन कर्तुः उक्तत्वं वर्तते कर्मणः उक्तत्वं नास्ति। यदि कर्मणः उक्तत्वं नास्ति तदा नारदम् अबोधि इति वाक्यं स्यात्। कथं नारदः इति अबोधि? विद्वद्भिः कविभिः माघ कविभिः इति कथम उक्तम इति अत्र शंका वर्तते। सर्वेषु व्याकरण ग्रंथेषु ताम शंकां नूतनाम इमां शंकां मनसि कृत्य नागेशः उत्तरयितुम् इदानीम् इच्छति। तर्हि नारदः इति अबोधि सः इति कर्ता वर्तते। सः द्वारिका निवासी भगवान् श्रीकृष्णः सः अबोधि। किम अबोधि? नारदम इति अबोधि इति वाक्येन भाव्यं, किन्तु आचार्येण उक्तं नारदः इति अबोधि। तर्हि कथं नारदः इति प्रथमान्तम् अत्र द्वितीयान्तेन भाव्यं, प्रथमान्तं कथम् आगतम्? एतादृशी शंका इदानीं वर्तते। तां शंकां उत्तरयति नागेशभट्टः। सः कथयति नागेशभट्टः, अमुं नारदम् इत्यबोधि सः। इदं वाक्यं तावत्
काव्ये आगतमस्ति। तर्हि कर्मणः प्रतीतिः किं नारदेन भवति? आहोस्यत नारद इति समुदायेन भवति। यतो हि सः इति श्रीकृष्णः, भगवान् श्रीकृष्णः इति सर्वथा ज्ञातवान् अयं नारदः इति आगच्छति इति कृष्णः ज्ञातवान्, जानाति कृष्णः तस्मिन् काले। तर्हि कृष्णस्य यद् ज्ञानम् आसीत् नारद विषयकं, कृष्णीय यद् ज्ञानं वर्तते नारद विषयकं ज्ञानं, कृष्णीयं ज्ञानं, तस्य ज्ञानस्य आकारः कीदृशः, ज्ञानस्य आकारः वर्तते, ज्ञानस्वरूपं कीदृशं वर्तते। नारद विषयकं यद् ज्ञानं वर्तते कृष्णीयं ज्ञानं, तद् ज्ञानं न तद् ज्ञानं नारद विषयकं कृष्णीयं यद् ज्ञानं वर्तते तस्यैव ज्ञानस्य इदानीम् अनुकरणं कृत्वा कविः इदानीं लिखति नारद इति। यतो हि प्रायेण सर्वत्र अनुकरणं यत्र भवति तत्र इति शब्दस्य प्रयोगः दृश्यते। प्रायेण गवित्ययमा तस्मिन्निति तस्मादिति सर्वत्र अनुकरणस्थले इति शब्दस्य प्रयोगः। अत्र नारद इति कस्य अनुकरणं? कृष्णीय ज्ञानाकारस्य अनुकरणं। भगवतः श्रीकृष्णस्य मनसि अन्तः यादृशं ज्ञानं नारद विषयकं तस्यैव ज्ञानाकारस्य अनुकरणं नारद इति शब्देन भवति। अतएव इति शब्दस्य प्रयोगः। तर्हि नारद इति अनुकरणं वर्तते। यदि अनुकरणं नारद इति वर्तते, यदि तस्मात् कर्मणः प्रतीतिः, कृष्णीय ज्ञानी कर्मणः बोधः भवति स्म। कृष्णस्य यद् ज्ञानमासीत् नारद विषयकं तस्मिन् ज्ञानी तावत् कर्मत्व विशिष्टं नारद विषयकं ज्ञानमासीत्। तर्हि कर्मत्व विशिष्टं नारद विषयकं यद् ज्ञानं कृष्णीयं वर्तते तस्यैव ज्ञानस्य इदानीं ज्ञानाकारस्य इदानीं कविना तावत् अनुकरणं कृतं। तर्हि यदि अनुकरणं कृतं कर्मत्व विशिष्ट नारद विषयकं ज्ञानस्य, तद् ज्ञानं बोधयितुं, कर्मत्व विशिष्ट नारद विषयकं ज्ञानं बोधयितुं इदानीं नारद इति शब्दस्य प्रयोगः आचार्येण तावत् काव्ये प्रयोगः कृतः। तत्र इदानीं न हि नारद इति प्रथमान्तं पदं कर्मत्वं बोधयितुं क्षमं वर्तते, न वा इति इत्याकारकं स्वतन्त्रं निपातं स्वतन्त्र निपात अव्ययं प्रथमान्तं न कर्मत्वं बोधयितुं क्षमं वर्तते। अपि तु नारद इति इत्याकारकं यद् प्रथमान्त घटितं समुदितं यत् वाक्यं वर्तते नारद इति समुदायः, अयं समुदायः कर्मत्वं बोधयितुं क्षमं वर्तते। न केवलं नारदः प्रथमान्तं कृष्णीय ज्ञानं बोधयितुं क्षमते, न वा इति निपाताव्ययं कृष्णीयं ज्ञानं कर्मत्व विशिष्टं ज्ञानं बोधयितुं क्षमते। अपि तु कृष्ण नारद इति इत्याकारकः यः समुदायः, सः समुदायः कर्मत्वं प्रतिपादयितुम् इदानीं शक्नोति। यदि कर्मत्व प्रतिपादयितुं नारद इति समुदायः शक्नोति, तदा नारद इति प्रथमान्त घटितः यः समुदायः नारद इति अयं समुदायः न हि प्रातिपदिकत्वेन भवितुमर्हति। नेदं प्रातिपदिकम् अयं समुदाय प्रातिपदिकं नास्ति। द्वितीया कस्माद् आगच्छति? प्रातिपदिकाद् आगच्छति। अतः कर्मत्व बोधक सामर्थ्यं नारद इति समुदाये वर्तते। समुदायस्तु अप्रातिपदिकम्, अप्रातिपदिकत्वेन अत्र द्वितीया नागता। इदं तत्त्वमासीत् न अत्र निपातेन उक्तता वर्तते इति। यदि प्राचीनैः एवम् उच्येत नारदः इति प्रथमा कथमागता, तर्हि निपातेन अभिधानं स्वीकर्तव्यं। निपातस्तावद् इति वर्तते, अतः इति निपातेन नारदवृत्तिकर्मत्वस्य अभिधानं स्वीकरणीयं। यदि निपातेन अभिधानं न स्वीक्रियते तदा नारद इत्यत्र प्रथमा न स्यात्। यत् प्राचीनैः अङ्गीक्रियते तन्न समीचीनं। यतो हि अत्र इति शब्देन अत्र निपातं इति शब्देन कर्मवृत् नारदवृत्तिकर्मत्वस्य विधानं नास्ति। अत्र द्वितीया कथं नागता? नारद इति समुदायेन कर्मणः तावद् बोधो भवति, न नारदेन कर्मणः बोधो भवति, न इति शब्देन कर्मणः बोधो भवति। कृष्णीय ज्ञानस्य यद् अनुकरणं वर्तते तद् अनुकरणं नारद इति वर्तते। नारद इति समुदायेन तावद् बोधः कर्मणः बोधो भवति। सः समुदायः न प्रातिपदिकम्, अतएव अप्रातिपदिकत्वात् तत्र द्वितीया नागता। न केनचिद् अत्र उक्तता वर्तते इति, केनचिद् निपातेन अत्र कर्मणः अभिहितत्वं न वर्तते
इति नागेशः इदानीं तावत् स्वीकरोति अतः निपातेन अभिधानं नाभ्युपेयम्। इदानीम् अहं पठामि, भवन्तः शृण्वन्तु कीदृशं तात्पर्यम् इदानीं नागेशः विस्फोरयति। प्राचीनानां किमपि मतमासीत् यद् निपातेन अभिधानं स्वीकर्तव्यं, तत् मतम् इदानीं खण्डयति। अमुम नारद इत्यवोधिसः इत्यादौ नारद इति पदद्वयं नारद इति इत्याकारकः यः समुदायः इति श्रीकृष्णीय ज्ञानाकारानुकरणं श्रीकृष्णस्य कर्मत्व विशिष्ट नारद विषयकं यद् ज्ञानं कृष्णे वर्तते तदीय कृष्णीय ज्ञानाकारस्य अनुकरणं नारद इति। अतः नारद इति एतत् शब्देन अभिलप्यमानः यः कृष्णीय ज्ञानस्य आकारः कर्मत्व विशिष्टः तदेव स एव समुदायः कर्मत्वं बोधयितुं शक्नोति। किन्तु प्रथमान्त घटितस्य नारद इत्यस्य अप्रातिपदिकत्वात् प्रातिपदिकत्वाभावात् नात्र द्वितीया किन्तु निपातेन तावद् इदानीम् अभिधानं जातम् इति वक्तुम् अशक्यं। द्वितीया तो स्वयमेव न प्राप्ता प्रातिपदिकत्वाभावात्। अतः नारदित्यबोधिशा इत्यत्रापि द्वितीया न प्राप्ता निपातस्य अविद निपातेन अभिधानमिति नाभ्युपेयम्। अतः निपातेन अभिधानं भवतीति नैव स्वीकार्यम् इति नागेशभट्टेन नारदित्यबोधिशः इत्यत्रापि समाधानं कृतं। विश्ववृक्षोऽपि इत्यत्र इष्यते पदमध्याहृत्य समाधानं कृतम्। एवञ्च सर्वथा तावत् निपातेन अभिधानम् इति खण्डितम्। अत एव अग्रे प्रमाणं तावत् नागेशभट्टः उपन्यस्यति। अत एव अधिहरि इत्यादौ समासः। यदि निपातेन उक्तं स्यात् निपातेन कारकम् उक्तं स्यात् तदा हरौ अधीति अधिनिपातेन हरिवृत्ति अधिकरणत्वस्य अभिधानं स्यात् तदा अभीते अधिकरणे सप्तमी कथम् आगच्छेत्। यदि सप्तमी नागच्छेत् तदा समासः कथं स्यात्। अधिहरिति समस्तस्य पदस्य सिद्धि कथं स्यात् विभावयन्तु भवन्तः। अध हरौ अधि विग्रहवाक्यं मया इदानीम् उपादीयते। हरौ अधि अधिति निपातेन किं तावदुक्तं भवति कारकं हरिवृत्ति अधिकरण कारकम उक्तम भवति। यदि हरिवृत्ति अधिकरणत्वम् उक्तं तर्हि उक्ते अधिकरणे सप्तमी नागमिष्यति। यदि सप्तमी नागमिष्यति तर्हि सप्तम्यर्थ द्योतको यो अधि विभक्त्यर्थे वर्तमाने यदव्ययम् विभक्त्यर्थ अधिकरणं तस्मिन् अर्थे वर्तमानस्य अव्ययस्य समासो भवति। इदानीं विभक्त्यर्थः अधिकरणमस्त्येव नहीं, यतोहि अधिति निपातेन हरिवृत्ति अधिकरणम् उक्तम्। उक्ते अधिकरणे प्रथमा आगमिष्यति स तु प्रातिपदिकार्थः न तावद् अधिकरणम्। अतः अधिकरणे वर्तमानं यदव्ययं तद्विभक्त्यन्तेन इत्यादि समासो न भविष्यति। एतत् सर्वम् अग्रे अस्माभिः विचारयिष्यते। अत्रैव समयः इदानीं समाप्तः। अत्रैव अहं विरमामि। सर्वेपि आचार्याः विद्वांसः धन्यवादार्हाः। अहं सर्वेभ्यः धन्यवादं प्रददामि। अत्रैव विरमामि। धन्यवादः।